ॐ श्रीगणेशाय नमः। बृहस्पतये नमः। बृहस्पतिस्तोत्रम्। ॐ अस्य श्रीबृहस्पतिस्तोत्रस्य गृत्समदऋषिः अनुष्टुप् छन्दः। बृहस्पतिर्देवता बृहस्पति प्रीत्यर्थं पाठे विनियोगः। ॐ गुरुर्बृहस्पतिर्जीवः सुराचार्यो विदाम्बरः वागीशोधिषणो दीर्घ श्मश्रुः पीताम्बरो युवा सुधादृष्टिर्ग्रहाधीशो ग्रहपीडापहारकः दयाकरः सौम्यमूर्तिः सुरार्च्यः कुमलद्युतिः लोकपूज्यो लोकगुरो नीतिज्ञो नीतिकारकः तारापतिश्चाङ्गिरसो वेदवैद्यपितामहः भक्त्या बृहस्पतिं स्मृत्वा नामान्येतानि यः पठेत् अरोगे बलवान् श्रीमान् पुत्रवान् स भवेन्नरः जीवेद्वर्षशतं मर्त्यो पापं नश्यति यः पूजयेत् गुरुदिने पीतगन्धाक्षताम्बरैः पुष्पदीपोपहारैश्च पूजयित्वा बृहस्पतिं ब्राह्मणान् भोजयित्वा च पीडा शान्तिर्भवेत् गुरोः। ॐ अस्य श्रीबृहस्पतिस्तोत्रस्य गृत्समदऋषिः अनुष्टुप् छन्दः। बृहस्पतिर्देवता बृहस्पति प्रीत्यर्थं पाठे विनियोगः। ॐ गुरुर्बृहस्पतिर्जीवः सुराचार्यो विदाम्बरः वागीशोधिषणो दीर्घ श्मश्रुः पीताम्बरो युवा सुधादृष्टिर्ग्रहाधीशो ग्रहपीडापहारकः दयाकरः सौम्यमूर्तिः सुरार्च्यः कुमलद्युतिः लोकपूज्यो लोकगुरो नीतिज्ञो नीतिकारकः तारापतिश्चाङ्गिरसो वेदवैद्यपितामहः भक्त्या बृहस्पतिं स्मृत्वा नामान्येतानि यः पठेत् अरोगे बलवान् श्रीमान् पुत्रवान् स भवेन्नरः जीवेद्वर्षशतं मर्त्यो पापं नश्यति यः पूजयेत् गुरुदिने पीतगन्धाक्षताम्बरैः पुष्पदीपोपहारैश्च पूजयित्वा बृहस्पतिं ब्राह्मणान् भोजयित्वा च पीडा शान्तिर्भवेत् गुरोः। ॐ अस्य श्रीबृहस्पतिस्तोत्रस्य गृत्समदऋषिः अनुष्टुप् छन्दः। बृहस्पतिर्देवता बृहस्पति प्रीत्यर्थं पाठे विनियोगः। ॐ गुरुर्बृहस्पतिर्जीवः सुराचार्यो विदाम्बरः वागीशोधिषणो दीर्घ श्मश्रुः पीताम्बरो युवा सुधादृष्टिर्ग्रहाधीशो ग्रहपीडापहारकः दयाकरः सौम्यमूर्तिः सुरार्च्यः कुमलद्युतिः लोकपूज्यो लोकगुरो नीतिज्ञो नीतिकारकः तारा
तारापतिश्चाङ्गिरसो वेदवैद्यपितामहः भक्त्या बृहस्पतिं स्मृत्वा नामान्येतानि यः पठेत् आरोग्ये बलवान् श्रीमान् पुत्रवान् स भवेन्नरः जीवेद्वर्षशतं मर्त्यो पापं नश्यति नश्यति यः पूजयेत् गुरुदिने पीतगन्धाक्षताम्बरैः पुष्पदीपोपहारैश्च पूजयित्वा बृहस्पतिं ब्राह्मणान् भोजयित्वा च पीडा शान्तिर्भवेत् गुरोः। ॐ अस्य श्रीबृहस्पतिस्तोत्रस्य गृत्समदऋषिः अनुष्टुप् छन्दः। बृहस्पतिर्देवता बृहस्पतिप्रीत्यर्थं पाठे विनियोगः। ॐ गुरुर्बृहस्पतिर्जीवः सुराचार्यो विदाम्बरः वागीशोऽधिषणो दीर्घ श्मश्रुः पीताम्बरो युवा सुधादृष्टिर्ग्रहाधीशो ग्रहपीडापहारकः दयाकरः सौम्यमूर्तिः सुरार्च्यः कुमलद्युतिः लोकपूज्यो लोकगुरो नीतिज्ञो नीतिकारकः तारापतिश्चाङ्गिरसो वेदवैद्यपितामहः भक्त्या बृहस्पतिं स्मृत्वा नामान्येतानि यः पठेत् आरोग्ये बलवान् श्रीमान् पुत्रवान् स भवेन्नरः जीवेद्वर्षशतं मर्त्यो पापं नश्यति नश्यति यः पूजयेत् गुरुदिने पीतगन्धाक्षताम्बरैः पुष्पदीपोपहारैश्च पूजयित्वा बृहस्पतिं ब्राह्मणान् भोजयित्वा च पीडा शान्तिर्भवेत् गुरोः। ॐ अस्य श्रीबृहस्पतिस्तोत्रस्य गृत्समदऋषिः अनुष्टुप् छन्दः। बृहस्पतिर्देवता बृहस्पतिप्रीत्यर्थं पाठे विनियोगः। ॐ गुरुर्बृहस्पतिर्जीवः सुराचार्यो विदाम्बरः वागीशोऽधिषणो दीर्घ श्मश्रुः पीताम्बरो युवा सुधादृष्टिर्ग्रहाधीशो ग्रहपीडापहारकः दयाकरः सौम्यमूर्तिः सुरार्च्यः कुमलद्युतिः लोकपूज्यो लोकगुरो नीतिज्ञो नीतिकारकः तारापतिश्चाङ्गिरसो वेदवैद्यपितामहः भक्त्या बृहस्पतिं स्मृत्वा नामान्येतानि यः पठेत् आरोग्ये बलवान् श्रीमान् पुत्रवान् स भवेन्नरः जीवेद्वर्षशतं मर्त्यो पापं नश्यति नश्यति यः पूजयेत् गुरुदिने पीतगन्धाक्षताम्बरैः पुष्पदीपोपहारैश्च पूजयित्वा बृहस्पतिं ब्राह्मणान् भोजयित्वा च पीडा शान्तिर्भवेत् गुरोः। ॐ अस्य श्रीबृहस्पतिस्तोत्रस्य गृत्समदऋषिः अनुष्टुप् छन्दः। बृहस्पतिर्देवता बृहस्पतिप्रीत्यर्थं पाठे विनियोगः।
ॐ गुरुर्बृहस्पतिर्जीवः सुराचार्यो विदाम्बरः वागीशोधिषणो दीर्घ श्मश्रुः पीताम्बरो युवा सुधादृष्टिर्ग्रहाधीशो ग्रहपीडापहारकः दयाकरः सौम्यमूर्तिः सुरार्च्यः कुमलद्युतिः लोकपूज्यो लोकगुरो नीतिज्ञो नीतिकारकः तारापतिश्चाङ्गिरसो वेदवैद्यपितामहः भक्त्या बृहस्पतिं स्मृत्वा नामान्येतानि यः पठेत् अरोगे बलवान् श्रीमान् पुत्रवान् स भवेन्नरः जीवेद्वर्षशतं मर्त्यो पापं नश्यति नश्यति यः पूजयेत् गुरुदिने पीतगन्धाक्षताम्बरैः पुष्पदीपोपहारैश्च पूजयित्वा बृहस्पतिं ब्राह्मणान् भोजयित्वा च पीडा शान्तिर्भवेत् गुरोः। ॐ अस्य श्रीबृहस्पतिस्तोत्रस्य गृत्समदऋषिः अनुष्टुप् छन्दः बृहस्पतिर्देवता बृहस्पतिप्रीत्यर्थं पाठे विनियोगः। ॐ गुरुर्बृहस्पतिर्जीवः सुराचार्यो विदाम्बरः वागीशोधिषणो दीर्घ श्मश्रुः पीताम्बरो युवा सुधादृष्टिर्ग्रहाधीशो ग्रहपीडापहारकः दयाकरः सौम्यमूर्तिः सुरार्च्यः कुमलद्युतिः लोकपूज्यो लोकगुरो नीतिज्ञो नीतिकारकः तारापतिश्चाङ्गिरसो वेदवैद्यपितामहः भक्त्या बृहस्पतिं स्मृत्वा नामान्येतानि यः पठेत् अरोगे बलवान् श्रीमान् पुत्रवान् स भवेन्नरः जीवेद्वर्षशतं मर्त्यो पापं नश्यति नश्यति यः पूजयेत् गुरुदिने पीतगन्धाक्षताम्बरैः पुष्पदीपोपहारैश्च पूजयित्वा बृहस्पतिं ब्राह्मणान् भोजयित्वा च पीडा शान्तिर्भवेत् गुरोः। ॐ अस्य श्रीबृहस्पतिस्तोत्रस्य गृत्समदऋषिः अनुष्टुप् छन्दः बृहस्पतिर्देवता बृहस्पतिप्रीत्यर्थं पाठे विनियोगः। ॐ गुरुर्बृहस्पतिर्जीवः सुराचार्यो विदाम्बरः वागीशोधिषणो दीर्घ श्मश्रुः पीताम्बरो युवा सुधादृष्टिर्ग्रहाधीशो ग्रहपीडापहारकः दयाकरः सौम्यमूर्तिः सुरार्च्यः कुमलद्युतिः लोकपूज्यो लोकगुरो नीतिज्ञो नीतिकारकः तारापतिश्चाङ्गिरसो वेदवैद्यपितामहः भक्त्या बृहस्पतिं स्मृत्वा नामान्येतानि यः पठेत् अरोगे बलवान् श्रीमान् पुत्रवान् स भवेन्नरः जीवेद्वर्षशतं मर्त्यो पापं नश्यति नश्यति यः पूजयेत् गुरुदिने पीतगन्धाक्षताम्बरैः
पुष्पदीपोपहारैश्च पूजयित्वा बृहस्पतिं ब्राह्मणान् भोजयित्वा च पीडा शान्तिर्भवेद्गुरोः। ॐ अस्य श्रीबृहस्पतिस्तोत्रस्य गृत्समदऋषिः अनुष्टुप् छन्दः। बृहस्पतिर्देवता बृहस्पतिप्रीत्यर्थं पाठे विनियोगः। ॐ गुरुर्बृहस्पतिर्जीवः सुराचार्यो विदाम्बरः वागीशोऽधिषणो दीर्घ श्मश्रुः पीताम्बरो युवा सुधादृष्टिर्ग्रहाधीशो ग्रहपीडापहारकः दयाकरः सौम्यमूर्तिः सुरार्च्यः कुमलद्युतिः लोकपूज्यो लोकगुरो नीतिज्ञो नीतिकारकः तारापतिश्चाङ्गिरसो वेदवैद्यपितामहः भक्त्या बृहस्पतिं स्मृत्वा नामान्येतानि यः पठेत् आरोग्ये बलवान् श्रीमान् पुत्रवान् स भवेन्नरः जीवेद्वर्षशतं मर्त्यो पापं नश्यति नश्यति यः पूजयेत् गुरुदिने पीतगन्धाक्षताम्बरैः पुष्पदीपोपहारैश्च पूजयित्वा बृहस्पतिं ब्राह्मणान् भोजयित्वा च पीडा शान्तिर्भवेद्गुरोः। ॐ अस्य श्रीबृहस्पतिस्तोत्रस्य गृत्समदऋषिः अनुष्टुप् छन्दः। बृहस्पतिर्देवता बृहस्पतिप्रीत्यर्थं पाठे विनियोगः। ॐ गुरुर्बृहस्पतिर्जीवः सुराचार्यो विदाम्बरः वागीशोऽधिषणो दीर्घ श्मश्रुः पीताम्बरो युवा सुधादृष्टिर्ग्रहाधीशो ग्रहपीडापहारकः दयाकरः सौम्यमूर्तिः सुरार्च्यः कुमलद्युतिः लोकपूज्यो लोकगुरो नीतिज्ञो नीतिकारकः तारापतिश्चाङ्गिरसो वेदवैद्यपितामहः भक्त्या बृहस्पतिं स्मृत्वा नामान्येतानि यः पठेत् आरोग्ये बलवान् श्रीमान् पुत्रवान् स भवेन्नरः जीवेद्वर्षशतं मर्त्यो पापं नश्यति नश्यति यः पूजयेत् गुरुदिने पीतगन्धाक्षताम्बरैः पुष्पदीपोपहारैश्च पूजयित्वा बृहस्पतिं ब्राह्मणान् भोजयित्वा च पीडा शान्तिर्भवेद्गुरोः। ॐ अस्य श्रीबृहस्पतिस्तोत्रस्य गृत्समदऋषिः अनुष्टुप् छन्दः। बृहस्पतिर्देवता बृहस्पतिप्रीत्यर्थं पाठे विनियोगः। ॐ गुरुर्बृहस्पतिर्जीवः सुराचार्यो विदाम्बरः वागीशोऽधिषणो दीर्घ श्मश्रुः पीताम्बरो युवा सुधादृष्टिर्ग्रहाधीशो ग्रहपीडापहारकः दयाकरः सौम्यमूर्तिः सुरार्च्यः कुमलद्युतिः लोकपूज्यो लोकगुरो नीतिज्ञो नीतिकारकः
तारापतिश्चाङ्गिरसो वेदवैद्यपितामहः भक्त्या बृहस्पतिं स्मृत्वा नामान्येतानि यः पठेत् आरोग्ये बलवान् श्रीमान् पुत्रवान् स भवेन्नरः जीवेद्वर्षशतं मर्त्यो पापं नश्यति नश्यति यः पूजयेत् गुरुदिने पीतगन्धाक्षताम्बरैः पुष्पदीपोपहारैश्च पूजयित्वा बृहस्पतिं ब्राह्मणान् भोजयित्वा च पीडा शान्तिर्भवेत् गुरोः। ॐ अस्य श्रीबृहस्पतिस्तोत्रस्य गृत्समदऋषिः अनुष्टुप् छन्दः बृहस्पतिर्देवता बृहस्पतिप्रीत्यर्थं पाठे विनियोगः। ॐ गुरुर्बृहस्पतिर्जीवः सुराचार्यो विदाम्बरः वागीशोधिषणो दीर्घ श्मश्रुः पीताम्बरो युवा सुधादृष्टिर्ग्रहाधीशो ग्रहपीडापहारकः दयाकरः सौम्यमूर्तिः सुरार्च्यः कुमलद्युतिः लोकपूज्यो लोकगुरो नीतिज्ञो नीतिकारकः तारापतिश्चाङ्गिरसो वेदवैद्यपितामहः भक्त्या बृहस्पतिं स्मृत्वा नामान्येतानि यः पठेत् आरोग्ये बलवान् श्रीमान् पुत्रवान् स भवेन्नरः जीवेद्वर्षशतं मर्त्यो पापं नश्यति नश्यति यः पूजयेत् गुरुदिने पीतगन्धाक्षताम्बरैः पुष्पदीपोपहारैश्च पूजयित्वा बृहस्पतिं ब्राह्मणान् भोजयित्वा च पीडा शान्तिर्भवेत् गुरोः।